तच्चक्षुरुदेवहितं पुरस्तात् शुक्रमुच्चरतः पश्येम शरदश्यतं जीवेम शरदश्यतं शृणुयाम शरदश्यतं प्रभ्रवाम शरदश्यतं मादीनास्याम शरदश्यतात् श्रीर्वर्चस्वमायुष्यमारोग्यमाविधात् शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः श्री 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 सहस्रलिंगेश्वर स्वामी संपूर्णानुग्रह कृपा कटाक्ष फलसिद्धिरस्तु गोत्राभिवृद्धिरस्तु वंशाभिवृद्धिरस्तु दिनदिनाभिवृद्धिरस्तु उद्योगरंगेन व्यापाररंगेन दिनदिनाभिवृद्धिरस्तु सकल सन्मंगलानि भवन्तु तथास्तु।